अत अन्नसूक्तम्। अहमस्मि प्रथमजा ऋतस्य पूर्वं देवेभ्यो अमृतस्य नाभिः यो मा दधाति स इदेव मावाह। अहमन्नमन्नमदन्तमद्मि पूर्वमग्नेरपि दहत्यन्नं यत्तौहासाते अहमुत्तरेषु व्यात्तमस्य पशवः सुजम्बम् पश्यन्ति धीराः प्रचरन्ति पाकाः। जहाम्यन्यन्न जहाम्यन्यम् अहमन्नं वशमिच्छरामि समानमर्थं वर्येमि भुञ्जते को मामन्नं मनुष्योदयेत। पराके अन्नन्निहितं लोक एतत् विश्वैर्देवैः पितृभिर्गुप्तमन्नं यदद्यते लुप्यते यत्परोप्यते शततमी सा तनुर्मे बभूव। महान्तौ चरु सकृद्दुग्धेन पप्रौ दिवं च पृश्निपृथिवीं च साकम् तत्संपिबन्तो न मिनन्ति वेदसः नैतद्भूयो भवति कोकनीयः। अन्नं प्राणमन्नमपानमाहुः अन्नं मृत्युन्तमुजीवातुमाहुः अन्नं ब्रह्माणो जरसं वदन्ति अन्नमाहुः प्रजननं प्रजानाम्। मोघमन्नं विन्दते अप्रचेताः सत्यं ब्रवीमि वदयित्सतस्य नार्यमणं पुष्यति नो सखायं केवलागो भवति केवलाधी। अहं मेघस्तनयन्वर्षन्नस्मि मामदन्त्यहमज्ञन्यान् अहगुं सदमृतो भवामि मदाधित्या अधि सर्वे तपन्ति।